श्रीवेदपुरुषाय नमः। हरि ओं। क्षतरसि यजो नीरसि क्षतरसि नाभिरसि मातवा हिग्गुंसेन्नमा माहिग्गुंसेः निखसादधृतव्रतो वरुणः पस्त्यासवा साम्राज्याय सुक्रतुः मृत्योः पाहि विद्योत् पाहि देवस्यतवा सवितुः परशवे सविनोर्बाहुभ्याम् ऊषणो हस्ताभ्यां अश्विनोर्भैखज्येन तेजसे ब्रह्मवर्चसाय भिखिञ्चामि सरस्वत्यै भैखज्येन वीर्जा यान्नाद्याय भिखिञ्चामीन्द्रस्येन्द्रिये णबलाय शर्यै जशसे भिखिञ्चामि कौशिकतमोऽशिकसमैतवाकायतवा सुश्लोकसुमङ्गलसत्यराजन्न शिरो मे शरीर्जशो मुखान्तविखिः केशाश्च श्मश्रूणि राजा मे पराणो अमृतगुं सम्राट् चक्षुर्विराट् श्रोत्रम् जिह्वा मे भद्रं वाङ्महो मनोमन्योः स्वराड्भामः मोदाः परमोदा अङ्गुलीरङ्गनिमितरं मे सहः बाहू मे बलमेन्द्रियगुं हस्तौ मे कर्मवीर्यम् आत्मा क्षतरमुरो मम पृष्टिर्मे राष्ट्रमुदरमग्गुं सौग्रीवाश्च शरोणि ऊरो अरतनी जानोनि विशो मेऽङ्गनि सर्वतः नाभिर्मे चित्तं विज्ञानं पायुर्मे क्वचिद्भसत आनन्दनन्दावाण्डौ मे भगः सौभाग्यं पसः जङ्घाभ्यां पद्भ्यां धर्मोऽस्मि विशिराजा परतिष्ठितः परतिक्षतरे परतिष्ठामि राष्ट्रे परत्यशवे परतिष्ठामि गोखु प्रत्यङ्गे परतिष्ठाम्यात्मन् प्रतिपराणे परतिष्ठामि पुष्टे परतिद्यावा पृथिव्योः परतिष्ठामि जज्ञे तरया देवा एकादशतरयस्त्रिगुंशाः सुराधसः बृहस्पति पुरोहिता देवस्य सवितुः सवे देवा देवैरवन्तु मा प्रथमा द्वितीयैर्द्वितीयास्तृतीयैस्तृतीयाः सत्येन सत्यं जज्ञेन जज्ञो जजुर्भिर्जजुगुंखिसामभिः सामाञ्जर्भिर्चाः पुरोनुवाक्याभिः पुरोनुवाक्या जाज्याभिर्जाज्या पखटकारैर्पखटकारा आहुतिभिराहुतयो मे कामान् समर्थयन् तुभुः स्वाहा लोमानि प्रयतिर्मम तवङ्म आनतिरागतिः मा गुंसं म उपनतिर्बसवस्थिमज्जाम आनतिः जद्देवा देवहेडनं देवासश्चक्रेमा वयम् अग्निर्मातसमाधीन सोऽविषवान् मुञ्चतवग्गुं
हसः जदि दिवा जदि नक्तमेन गुंसि चक्रेमा वयं वायुर्मा तस्मादेन सोऽपिशवान्मुञ्चत्वग्गुं हसः जदि जाग्रति यदि स्वप्न एन गुंसि चक्रेमा वयं सूर्योमा तस्मादेन सोऽपिशवान्मुञ्चत्वग्गुं हसः जद्ग्रामे जदरण्ये जत्सभायां जदिन्द्रिये जच्छूद्रे जदर्जे जदेनश्चक्रेम वयं जदेकस्याधिधर्माणि तस्या वयजनमसि जदापो अग्न्या इति वरुणेति शपामहे ततो वरुणनो मुञ्च अवभृथनिचं पुणनिचेरुरसिनिचं पुनः अवदेवैर्देवकृतमेन यक्ष्यवमर्त्यैर्मर्त्यकृतं पुरुरावणो देवरिखस्पाहि समुद्रे ते हृदयमप्स्वन्तः सन्तवाभिषन्तवो खधिरुतापः सुमितरियान आप ओखधयः सन्तु दुर्मित्रियास्तस्मै सन्तु जोस्समान्तवेष्टिजन् च वयन् द्विखमः द्रुपदादिव मुमुचानः सविन्नः स्नातो मलादिव पूतं पवित्रेणेव जमापः शुन्धन्तु मैनसः उद्वयन्तमसस्परिसवः पश्यन्त उत्तरं देवं देवत्रासुर्जमगन्मज्जतिरुत्तमं अपो अद्यान्वचारि खग्गुं रसेन समसृक्ष्महि पयसवानगन आगमन्तं मा सग्गुं श्रेजवर्चसा परजया च धनेन च एधोऽस्येधिखे महि समिदसि तेजो मयि धेहि समाववर्ति पृथिवी समुखाः समुसूर्जः समुविश्वमिदं जगत् वैश्वानरज्योतिर्भूयासं विभून् कामान् व्यष्णवै भूः स्वाहा अभ्यादधामि समिधमगने व्रतपते त्वये व्रतं च श्रद्धां चोपैमीन्धे तव दीक्षितो अहं जतरब्रह्मचक्षतरं च सम्यं चौचरतः सः ताल्लोकं पुण्यं प्रज्ञेखं जतरदेवाः सहाग्निना जतरेन्द्रश्च वायुश्च सम्यं चौचरतः सः तल्लोकं पुण्यं प्रज्ञेखं जतरसेदर्न विद्यते अग्गुं शुनाते अग्गुं शुः पृच्छतां परुखा परुः गन्धस्ते सोममवतु मदाय रसो अच्युतः सिञ्चन्ति परिखिञ्चन्त्युत्सिञ्चन्ति पुनन्ति च सुरायै बभ्रुवै मदे किन्तव वदति किन्तवः धानावन्तं करं भिणमपूपवन्तमुक्थिनम् इन्द्रपरातर्जुहसवनः बृहदिन्द्राय गायतमरुतो व्रतरहन्तमम् जेन ज्योतिरजनयन्नरेता वृधो देवं देवा यजाग्रिवि अध्वर्जो अद्रिभिः सुतग्गुं सोमं पवित्र आनय पुनाहेन्द्राय पातवे जो भूतानामधिपतिर्जस्मिल्लोका अधिश्रिताः
ज ईशे महतो महांस्तेन गृह्णा मित्वा महं मयि गृह्णामित्वा महं उपयाम गृहीतोऽसि यशविभ्यान्तवा सरस्वत्यै त्वेन्दराय तवा सुत्रामण एकतेजो निरशविभ्यान्तवा सरस्वत्यै त्वेन्दराय तवा सुत्रामणे प्राणपामे अपानपाश्चक्षुःपाः श्रोत्रपाश्च मे वाचो मे विश्वभेखजो मनसोऽसि विलायकः अश्विन क्रेतस्य ते सरस्वती क्रेतस्येन्दरेण सुतराम्मण क्रेतस्य उपहूतस्य भक्षयामि समिद्ध इन्द्र उखसा मनीके पुरोरुचा पूर्वकृद्वा वृधानः त्रिभिर्देवैस्त्रिगुं शता वज्रबाहुर्जघानभृतरं विदुरो ववार नराशगुं सह परतिशूरो मीमा नस्तनूनपात् प्रतियज्ञस्य धाम गोभिर्वपावान् मधुना समञ्जन् हिरण्यैश्चन्द्री जजति परचेताः ईडितो देवैर्हरिवा अभिष्टिराजह्वानो हविखा शर्धमानः पुरन्दरो गोत्रभिद्वज्रबाहुरा यातु जज्ञमुपनो जुखाणः जुखाणो बर्हिरे हरिवान्न इन्दरः पराचीनगुंसीदत्प्रदिशा पृथिव्याः उर्परथाः परथमा नग्स्यो नमा द्वितीयैरक्तं वसुभिः सजोखाः इन्दरन्दुरः कवख्यो धावमाना परेखाणन् जन्तुजनयः सुपत्नीः द्वारो देवीरभितो विश्रयन्ता गुंसुवीरा वीरं प्रथमाना महोभिः उखासा नक्ता बृहती बृहन्तं पयसवती सुदुःखे शूरमिन्द्रं तन्तुं ततं पेशसा संवयन्ती देवानां देवन् जजतः सुरुक्मे दैव्यामिमानामनुखः पुरुतरा होताराविन्दरं प्रथमा सुवाचा मूर्धन्यज्ञस्य मधुना दधाना पराचीनं ज्योतिरेहविखा वृधातः तिसरो देवीरेहविखा वर्धमाना इन्दरं जुखाणा जनयो न पत्नीः अच्छिन्नन्तन्तुं पयसा सरस्वतीडा देवी भारती विश्वतूर्तिः त्वष्टा दधत्सुखममिन्दराय वृषणे पाकोचिष्टुर्जशसे पुरूणि वरेखा जजन् बृखणं भूरिरेता मूर्धन्यज्ञस्य समानक्तु देवान्न वनस्पतिरवसृष्टो न पाशैस्तमन्या समञ्जन्छमिता न देवः इन्द्रस्य हव्यैर्जठरं परिणानः स्वदाति जज्ञं मधुना घृतेन स्तोकानामिन्दुं परतिशूर इन्दुरवृखायमाणो वृखभस्तुराखाट घृतपुरुखा मनसा मोदमानाः स्वाहा देवा अमृतामादयन्ताम् आयात्विन्दरो वस उपन इह स्तुतः
सधमादस्तु शूरः वावृधानस्तविखीर्जस्य पूर्वीर्द्यौर्नक्षतरमभिभो ते पुख्यात आन इन्द्रो दूरादान आसा दभिष्टिकृतवसे जासदुग्रः ओजिष्ठेभिर्नरेपातिर्वज्रबाहुः संगे समत्सुतुर्वणिः परेतान्योन्न आन इन्द्रो हरिभिर्जातवच्छार्वाचीन वसेराधसे च तिष्ठाति बजरी मघवाभिरप्सीमन् जज्ञमनु न वाजसातौ तरातारमिन्द्रममितारमिन्द्रगुं हवे हवे सुहवगुं शूरमिन्द्रं भयामि शकरं पुरुहूतमिन्द्रगुसवस्तिनो मघवाधातविन्द्रः इन्द्रः सुतरामासववा अवोभिः सुमृडीको भवतु विश्ववेदाः बाधतान्दवेखो अभयं कृणोतु सुवीर्यस्य पतयः स्याम तस्य वयगुं सुमतौ जज्ञियस्यापि भद्रे सौमनसे स्याम ससुतरामासववा इन्द्र अस्मे आराच्यद्वेखः सनुतर्जुयोतु आमन्दरैरिन्द्रहरिभिर्जाहिमयुररोमभिः मात्वा केचिन्नियमन्विन्नपाशिनोति धन्वेवता इहि एवेदिन्दरं वरेखणं वज्रबाहुं वसिष्ठासो अभ्यर्चन्त्यर्कैः सनस्तुतो वीरवद्धातु गोमद्योऽयं पात स्वस्तिभिः सदा नः समिद्धो अग्निरश्विना तप्तो घर्म विराट्सुतः दुहे धेनुः सरस्वती सोमग्गं शुक्रमिहेन्द्रियं तनूपाभिखजा सुतेशविनोभा सरस्वती मध्वारजागुंसेन्द्रियमिन्द्राय पथिभिर्वहान्न इन्द्रायेन्दुग्गुं सरस्वती नराशग्गुं सेननग्नहुं अधातामश्विना मधुभेखजं भिखजा सुते आजह्वाना सरस्वतीन्द्रायेन्द्रियाणि वीर्जम् इडाभिरश्विना विखग्गुं समूर्जग्गुं सग्गुं रयिन्दधुः अश्विना नमुचेः सुतः सोमग्गुं शुक्रं परिसृता सरस्वती तमा भरद्वरेहिखेन्द्राय पातवे कवख्यो नव्यचस्वतीरश्विभ्यान्न दुरो दिशः इन्द्रो नरोदसे उभे दुहे कामान् सरस्वती उखासानक्तमश्विना दिवेन्द्रग्गुं सायमिन्द्रियैः सञ्जानाने सुपेशसा समञ्जाते सरस्वत्या पातन्न अश्विना दिवा पाहि नक्तग्गुं सरस्वती दैव्या होताराभिखजा पादमिन्द्रग्गुं स चासुते तिसरस्त्रेधा सरस्वती अश्विना भारतीडा तीव्रं परिसृता सोममिन्द्राय सुखवर्मदम् अश्विनाभेखजं मधुभेखजन्नः सरस्वती
इंदरे तवश्चा जशः शरियग्गुं रूपमधुः सुते ऋतुथेन्द्र वनस्पतिः शशमानः परिसृता कीलालमशविभ्यां मधुदुहे धेनुः सरस्वती गोभिर्नसो ममशविना मासरेण परिसृता समधातग्गुं सरस्वत्या स्वाहेन्द्रे सुतं मधु अश्विना हविरिन्द्रियन्नमुचेर्धिया सरस्वती आशुकरमासुराद्वसुमघमिन्द्राय जभ्रिरे जमशविना सरस्वती हविखेन्द्रमवर्धयन्न सबिभेदबलं मघन्नमुचा वासुरे सचा तमिन्द्रं पशवः स च शविनोभा सरस्वती दधाना अभ्यनूखत हविखा जज्ञ इन्द्रियैः ज इन्द्र इन्द्रियं दधुः सविता वरुणो भगः ससुतरामा हविक्पतिर्जजमानाय षश्चत सविता वरुणो दधद्यजमानाय दाशुखे आदत्तनमुचेर्वसुसुतरामा बलमिन्द्रियं वरुणः क्षतरमिन्द्रियं भगेन सविता श्रियं सुतरामा जशसा बलं दधाना जज्ञमाशत अश्विना गोभिरिन्द्रियमश्वेभिर्वीर्जं बलं हविखेन्द्रग्गुं सरस्वती जजमानमवर्धयन् ताना सत्या सुपेशसा हिरण्यवर्तनी नरा सरस्वती हविखमतीन्द्रकर्मसु नोवत ताभिखजासु कर्मणा सा सुदुघा सरस्वती सव्रतरः शतक्रतुरिन्द्राय दधुरिन्द्रियं जुवग्गुं सुरा ममशविना नमुचा वासुरे सचा विपिपानाः सरस्वतीन्द्रं कर्म स्वावत पुत्रमिव पितरा वश्विनो भेन्द्रा वधुः काव्यैर्दग्गुं सनाभिः जत्सुरामं व्यपिवः शचीभिः सरस्वती त्वामघवन्नभिषणका जस्मिन्नश्वास अरेखभास उक्षणो वशामेखा अवसृष्टा स आहुताः कीलालपे सोमपृष्ठाय वेधसे हृदामतिं जनय चारुमग्नये अहाव्यग्ने हविरास्येते श्रुचीवघृतं चम्वीवसोमः वाजसनिग्गुं रयिमस्मे सुवीरं प्रशस्तं धेहि जशसं बृहन्तम् अश्विना तेजसा चक्षुः प्राणेन सरस्वती वीर्जं वाचेन्द्रो बलेनेन्द्राय दधुरिन्द्रियं गोमदुःखुणा सत्याश्वावद्यातमश्विना वर्ते रुद्रान्नृपाज्यं नयत्परो नान्तर आदधरे खद्वृखण्वसु दुःशग्गुं सोमर्त्यो रिपुः तान आवोढमश्विना रयिं पिशङ्गसन्दर्शं तिष्ण्यावरिवो विदं पावकानः सरस्वती वाजे भिर्वाजिनीवती जज्ञं वष्टुधिया वसुः चोदयित्री सुनृतानां चेतन्ती सुमतीनां जज्ञं दधे सरस्वती
महो अर्णः सरस्वती परचेतयति केतुना धियो विश्वा विराजति इन्द्राया हि चित्रभानो सुता इमे त्वायवः अन्वीभिस्तना पूता सह इन्द्राया हि धिये हितो विप्रजूतः सुतावतः उपब्रह्माणि वाघतः इन्द्राया हि तुजान उपब्रह्माणि हरिवः सुतेदधिगवनश्च नः अश्विना पिबतां मधु सरस्वत्या सजोखसा इन्द्रः सुत्रामा वृत्रः जुखन्ता गुं सौम्यं मधु हरिः ॐ